ॐ नमः शिवाय। श्री शिव महापुराणं वायुसंहितायां उत्तरभागे अथषट्त्रिंशोऽध्यायः शिव प्रतिष्ठा विधिः। श्रीकृष्ण उवाच। भगवन् श्रोतुमिच्छामि प्रतिष्ठा विधिमुत्तमम्। लिंगस्यापि च वीरस्य शिवेन विहितं यथा। उपमन्युरुवाच। अनात्म प्रतिकूले तु दिवसे शुक्लपक्षके शिवशास्त्रोक्तमार्गेण कुर्याल्लिंगं प्रमाणवत्। स्वीकृत्यात् शुभस्थानं भूपरीक्षां विधाय च दशोपचारान् कुर्वीत लक्षणोद्वारपूर्वकान्। तेषां दशोपचाराणां पूर्वं पूज्य विनायकम् स्थानशुद्ध्यादिकं कृत्वा लिंगं स्नानालयं नयेत्। शलाकया काञ्चनया कुङ्कुमादिरसाक्तया लक्षितं लक्षणं शिल्पशास्त्रेण विलिखेत्ततः। अष्टमृत्सलिलैर्वात पञ्चमृत्सलिलैस्तथा लिंगं पिण्डिकया सार्ध पञ्चगव्यैश्च शोधयेत्। सवेदिकं समभ्यर्च दिव्याद्यं तु जलाशयम् नीत्वाधिवासयेत्तत्र लिंगं पिण्डिकया सह। अधिवासालये शुद्धे सर्वशोभासमन्विते सतोरणे सावरणे दर्भमाला समावृते दिग्गजाष्टकसम्पन्ने दिक्पालाष्टघटान्विते अष्टमङ्गलकैर्युक्ते कृतदिक्पालकार्चिते तैजसं दारवं वापि कृत्वा पद्मासनाङ्कितम्। भिन्नसेन्मध्यतस्तत्र विपुलं पीठकालयं द्वारपालान् समभ्यर्च भद्रादिश्चतुराक्रमात्। सुभद्रश्च विभद्रश्च सनन्दश्च विनन्दकः स्नापयित्वा समभ्यर्च लिंगं वेदिकया सह। सकूर्चाभ्यां तु वस्त्राग्यं समावेष्ट्य समन्ततः प्रापय्य सनकैस्तोयं पीठकोपरि सायेत्। प्राक्षिरस्कमधा सूत्रं पिण्डिकां चास्य पश्चिमे सर्वमङ्गलसंयुक्तं लिंगं तत्राधिवासयेत्। पञ्चरात्रं त्रिरात्रं वा एकरात्रमथापि वा विसृज्य पूजितं तत्र शोभयित्वा च पूर्ववत् सम्पूज्योत्सवमार्गेण शयनालयमानयेत्। तत्रापि शयनस्थानं कुर्यान्मण्डलमध्यतः शुद्धैर्जलैः स्नापयित्वा लिङ्गमभ्यर्चयेत् क्रमात्। ऐशान्यां पद्ममालिख्य शुद्धलिप्ते महीतले शिवकुम्भं शोधयित्वा तत्रावायशिवं यजेत्। वेदिमध्यं स्थितं पद्मं परिकल्प्य विधानतः तस्य पश्चिमतश्चापि चण्डिका पद्ममालिखेत्। क्षौमाद्यैर्वाहतैर्वस्त्रैः पुष्पैर्दर्भैरथापि वा प्रकल्प्य शयनं तस्मिन् हेमपुष्पं विनिक्षिपेत्। तत्र लिङ्गं समानीय सर्वमङ्गलनेश्वनैः रक्तेन वस्त्रयुग्मेन सकूर्चेन समन्तता सपिण्डिकया वेष्ट साययेच्च यथा पुरा। पुरस्तात् पद्ममालिख्य तद्दलेषु यथाक्रमम् विद्ये सकलसान्यस्येन् मध्ये शैवीं च वर्धनीम् परीत्य पद्मत्रितयं द्विजसत्तमा। ते चाष्टमूर्तया कल्प्या पूर्वाधिपरिता स्थिता चत्वारश्चाथवादिक्षु स्वद्धितारा सजापका। जुहुयुस्ते विरञ्चाद्यश्चतस्रो मूर्तया स्मृता देशिका प्रथमं तेषाम् ऐशान्यं पश्चिमेतवा। प्रधानहोमं कुर्वीत सप्तद्रव्यैर्यथाक्रमम् आचार्यात्पादमर्धं वा जुहुयुश्चापरे द्विज। प्रधानमेकमेवात्र जुहुयादथवा गुरुः पूर्वं पूर्णाहुतिं हुत्वा घृतेनाष्टोत्तरं शतम्। मूर्ध्नि मूलेन लिङ्गस्य शिवहस्तं प्रविन्यसेत्। शतमर्धं तदर्धं वा क्रमाद्रव्यैश्च सप्तभिः
हुत्वा हुत्तास्तसे लिंगं वेदिकां च पुनः पुनः पूर्णाहुतिं ततो हुत्वा क्रमाद्याच्च दक्षिणाम् आचार्यात्पादमर्धं वा उत्रेण स्थापतेरपि तदर्धं देवमन्येभ्यः सदस्येभ्यश्च शक्तितः तथा सभ्रे वृषम्भैमकोर्चं वापि निवेश्य च मृदं वसा पञ्चगव्यै पुनः शुद्ध जलेन च शोधितां चन्दनालिप्तां सभ्रे ब्रह्मशिलां क्षिपेत् करन्यासं तथा कृत्वा नवभिः शक्तिनामभिः हरितालादिघातु धातुश्च बीजगन्धौ सधैरपि शिवशास्त्रोक्तविधिना क्षिपेत् ब्रह्मशिलोपरि प्रतिलुङ्गं तु संस्थाप्य क्षीरं वृक्षसमुद्भवं स्थितं बुद्ध्वा तदुत्सृज्य लिङ्गं ब्रह्मशिलोपरि प्रागुदप्रवरां किञ्चित् स्थापयेन्मूलविद्यया पिण्डिकां चात संयोज्य साक्तं मूलमनुस्मरन् बन्धनं बन्धकद्रव्यै कृत्वा स्थानं विशोध्य च दत्त्वा चार्धं च पुष्पाणि कुर्युर्जवनिकां पुनः यथा योग्यं निषेकादिलिङ्गस्य पुरतस्तदा आनीय शयनस्थानात् कलशान् विन्यसेत् क्रमात् महापूजामथारभ्य सम्पूज्य कलशान् दश शिवमन्त्रमनुस्मृत्य शिवकुम्भजलान्तरे अङ्गुष्ठानामिकायोगात् आदाय तमुदीरयेत् नशेदीशानभागस्य मध्ये लिङ्गस्य मन्त्रवित् शक्तिनशेत् तथा विद्यां विद्ये सास्य यथा क्रमं लिङ्गमूले शिवजलैस्ततो लिङ्गं निषेचयेत् वर्धन्यां पिण्डिका लिङ्गं विद्ये च कलशै पुनः अभिषिच्यासनं पश्चात् आधाराद्यं प्रकल्पयेत् कृत्वा पञ्चकलान्यासं दीप्तं लिङ्गमनुस्मरेत् आवाहयेच्छिवौ साक्षात् प्राञ्जलि प्राङ्गुदङ्मुखः वृषाधिराजमारुह्य विमानं वा नभस्थलात् अलङ्कृतं सहायान्तं देव्या देवमनुस्मरन् सर्वाभरणसौभाढ्यं सर्वमङ्गलनेश्वनै ब्रह्मविष्णुमहेशार्कचक्राद्यैर्देवदानवै आनन्दक्लिन्न सर्वाङ्गैर्विन्यस्ताञ्जलिमस्तकै स्तुवद्भिरेव नृत्यद्भिर्नमद्भिरमितो भृतम् तथा पञ्चोपचारैश्च कृत्वा पूजां समापयेत् नाता परतरा कश्चिद्विदा पञ्चोपचारकात् प्रतिष्ठां लिङ्गवत् कुर्यात् प्रतिमास्वपि सर्वतः लक्षणोद्वारसमये कार्यं नयनमोचनं जलादिवाचे चयने सायेत्तां त्वदोमुखीं कुम्भोदसायिनां मन्त्रैरदितां सन्नियोजयेत् कृतालयां परामाहु प्रतिष्ठां कृतालयात् सक्ता कृतालया पश्चात् प्रतिष्ठा विधिमाचरेत् असक्तश्चेत् प्रतिष्ठाप्य लिङ्गं वीरमथापि वा शक्तेरनुगुणं पश्चात् प्रकुर्वीत शिवालयं गृहार्चां न पुनर्वक्षे प्रतिष्ठा विधिमुत्तमं कृत्वा कनीयसं वीरं लिङ्गं वा लक्षणान्वितम् अयने चोत्तरे प्राते शुक्लपक्षे शुभे दिने वेदीं कृत्वा शुभे देशे तत्राब्जं पूर्ववल्लिखेत् विकीर्य पुष्पादिर्मध्ये कुम्भं निधाय च परितस्तस्य चतुरा कलशान् दिक्षु विन्यसेत् पञ्चब्रह्माणि तद्बीजैस्तेषु पञ्चसु पञ्चभिः नस्य सम्पूज्य मुद्रादि दर्शयित्वाभिरक्ष च विशोध्यलिङ्गं वीरं वा मृतो यात्यर्यथा पुरा स्थापयेत् पुष्पसङ्च्छन्नमुत्तरस्थे वरासने निधाय पुष्पं शिरसि प्रोक्षयेत् प्रोक्षणी जलै समभ्यर्च पुनः पुष्पैर्जय शब्दादिपूर्वकं कुम्भैरीशान विद्यान्तै स्नापयेन्मूल विद्यया तथा पञ्चकलान्यासं कृत्वा पूजां च पूर्ववत् नित्यमाराधयेत्तत्र देव्या देवं त्रिलोचनम् एकमेवाथवा कुम्भं मूर्तिमन्त्रसमन्वितं नस्य पद्मान्तरे सर्वं शेषं पूर्ववदाचरेत् अत्यन्त तोपहतं लिङ्गं विशोध्य स्थापयेत् पुनः सम्प्रोक्षयेदुपहतं मनागुपहतं यजेत् लिङ्गानि बाणसंज्ञानि स्थापनीयानि वा न वा तानि पूर्वं शिवेनैव संस्कृतानि यतस्तथा शेषाणि स्थापनीयानि यानि दृष्टानि बाणवत् स्वयमुद्भूतलिङ्गे च दिव्ये चार्षे तथैव च
अपीठे पीठमावेश कृत्वा संप्रोक्षणं विधिं यजेत्तत्र शिवं तेषां प्रतिष्ठाना विधीयते दग्धं श्लथं शतांगं च चिपेलिंगं जलाशये संधानयोगं संधाय प्रतिष्ठा विधिमाचरेत् वीराद्वा विकलाद् लिंगाद् देव पूजा पुरासरम् उद्वाच हृदि संधानं त्यागं वा युक्तमाचरेत् एका पूजा वेतौ कुर्याद् द्विगुणमर्चनम् द्विरात्रे च महापूजां संप्रोक्षणमता परम् मासात् ऊर्ध्वमनेकाहं पूजा यदि विहन्यते प्रतिष्ठा प्रोक्ष्यते कैश्चित् कैश्चित् संप्रोक्षणाक्रमः संप्रोक्षणे तु लिङ्गादेर्देवमुद्वास्य पूर्ववत् अष्ट पञ्चक्रमेणैव स्नापयित्वा मृदं वसा गवां रसैश्च संस्नाप्य दर्भतूयैर्विशोध्य च प्रोक्षयेत् प्रोक्षणीतोयैर्मूले नाष्टोत्तरं शतं सपुष्पं सकुशं पाणिं न्यस्य लिङ्गस्य मस्तके पञ्चवारं जपेन्मूलमष्टोत्तरशतं ततः ततो मूलेन मूर्धादिपीठान्त संस्पृशेदपि पूजां च महतीं कुर्यात् देवमावाह्य पूर्ववत् अलद्धे स्थापिते लिंगे शिवस्थाने जलेथवा वर्णौ रवौ तथा व्योम्ने भगवन्तं शिवं यजेत् इति श्री शिव महापुराणे सप्तम्यां वाल्मीकि संहितामुत्तरभागे प्रतिष्ठा विधि वर्णनं नाम षट्त्रिंशोऽध्यायः अथ सप्तत्रिंशोऽध्यायः योग गति वर्णनं श्रीकृष्ण उवाच ज्ञाने क्रियायां चर्यायां सारमुद्रत्य संग्रहात् उक्तं भगवता सर्वं श्रुतं श्रुतिसमं मया इदानीं श्रोतुमिच्छामि योगं परमदुर्लभं साधिकारं च सांगं च सविधिं सप्रयोजनं यद्यस्ति मरणं पूर्वं योगाद्यनुपत्मर्दता सद्यः साधयितुं शक्यं येन स्यान्नात्महानरः तच्च तत्कारणं चैव तत् कालकरणानि च तद्भेदतारतम्यं च वक्तुमर्हसि तत्त्वतः उपमन्युर्वाच स्थाने पृष्टं त्वया कृष्ण सर्वप्रश्नार्थभेदिना तथा क्रमेण तत्सर्वं वक्षे शृणुसमाहिता निरुद्धवत्यन्तरस्य शिवे चित्तस्य निश्चला या वृत्ति सा समासेन योगास खलु पञ्चधा मन्त्रयोगास्पर्शयोगो भावयोगस्तथा परा अभावयोगा सर्वेभ्यो महायोगा परो मता मन्त्राभ्यासवशेनैव मन्त्रवाच्यार्थगोचरा अप्याक्षेपा मनोवृत्तिर्मन्त्रयोगा उदारिता प्राणायाममुखास्सैव स्पर्शयोगो विद्वीयते सामन्तस्पर्शनिमुक्तो भावयोगा प्रकीर्तितः बिलीनावयवं विश्वं रूपं सम्भाव्यते यथा अभावयोगा संप्रोक्तो नाभासाद् वस्तुना सतः शिवस्वभाव एवैकश्चिन्त्यते निरुपाधिकः यथा सैव मनोवृत्तिर्महायोग इहोच्यते दृष्टे तथानुश्राविके विरक्तं विषये मनः यस्य तस्याधिकारोऽस्ति योगे नान्यस्य कस्यचित् विषयद्वयदोषाणां गुणानामीश्वरस्य च दर्शनादेव सततं विरक्तं जायते मनः अष्टांगो वा षडांगो वा सर्वयोगा समासता यमश्च नियमश्चैव स्वस्तिकाद्यं तथासनम् प्राणायामा प्रत्याहारो धारणा ध्यानमेव च समाधिरिति योगाङ्गान्यष्टा भुक्तानि सूरिभिः आसनं प्राणसंरोधा प्रत्याहारोऽथ धारणा ध्यानं समाधिर्योगस्य षडङ्गानि समासता पृथक् लक्षणमेतेषां शिवशास्त्रे समीरितम् शिवागमेषु चान्येषु विशेषात्कामिकादिषु योगशास्त्रेष्वपि तथा पुराणेष्वपि केषु च अहिंसा सत्यमस्तेयं ब्रह्मचर्या परिग्रह यम इत्युच्यते सद्वि पञ्चावयवयोगतः शौचं तुष्टिस्तपाश्चैवं जपा प्रणिधिरेव च इति पञ्च प्रभेदा च नियमास्वांसभेदतः स्वस्तिकं पद मध्येन्दुं वीरं योगं प्रसादितं पर्यङ्कं च यथेष्टं च प्रोक्तमासनमस्तथा प्राणासुदेहजो वायुस्तस्यायामो निरोधनं तद्रेचकं पूरकं च कुम्भकं च त्रिधोच्यते
नासिकापुटमंगुल्या पीड्यैक मपरेण तु औदरं रेचयेद्वायुं तथायं रेचका स्मृता वायेन मरुता देयं धृतिवत् परिपूरयेत् नासापुटेनापरेण पूर्णात् पूरकं मतं न मुञ्चति न गृह्णाति वायुर्मन्तर्बहिस्थितं संपूर्णं कुम्भवत्तिष्ठेत् अचला स तु कुम्भकः रेचकाद्यं त्रयमिदं न द्रुतं न विलम्बितं तद्यताक्रमयोगेन त्वभ्यसेत्योग साधकः रेचकादिशियोऽभ्यासो नाडीशोधनपूर्वकः स्वेच्छोत्क्रमणपर्यन्ता प्रोक्तो योगानुशासने कन्यकादिक्रममवसात् प्राणायामनिरोधनम् तच्चतुर्धोपदिष्टं स्यान्मात्रा गुणविभागतः कन्यकस्तु चतुर्धा स्यात् स च द्वादशमात्रकः मध्यमस्तु द्विरुद्धातश्चतुर्विंशतिमात्रकः उत्तमस्तु त्रिरुद्धाता षड्विंशन्मात्रकः परः स्वेदकम्पादिजनका प्राणायामस्तदुत्तरः आनन्दोद्भवरूपाञ्च नेत्राश्रूणां विमोचनम् जल्पभ्रमणमूर्च्छाद्यं जायते योगिना परम् जानुं प्रदक्षिणीकृत्य न द्रुतं न विलम्बितम् अङ्गुलिस्फोटनं कुर्यात् सा मात्रेति प्रकीर्तिता मात्राक्रमेण विज्ञेया श्रोद्धात्क्रमयोगतः नाडीविशुद्धिपूर्वं तु प्राणायामं समाचरेत् अगर्भश्च सगर्भश्च प्राणायामो द्विधा स्मृतः जपं ध्यानं विना गर्भ सगर्भस्तत्समन्वयात् अगर्भाद्गर्भसंयुक्ता प्राणायामा सताधिका तस्मात् सगर्भं कुर्वन्ति योगिना प्राणसंयमम् प्राणस्य विजयादेव जीयन्ते देहवायवा प्राणोपानासमानश्च युधानुव्यान एव च नागाकूर्मश्च कृकिरो देवदत्तो धनञ्जयः प्रयाणं कुरुते यस्मात् तस्मात् प्राणो विधीयते अवाङ्नयत्यपानाख्यो यदाहारादिभुज्यते व्यानुव्यानसयत्यङ्गान्यशेषाणि विवर्धयन् उद्बीजयति मर्माणीत्युदानो वायुरीरितः समं नयति सर्वाङ्गं समानस्तेन गीयते उद्गारे नाग आख्याता कूर्म उन्मीलिने स्थिता कृकराच्छवतौ गेयो देवदत्तो विजृम्भणे न जहाति मृतं चापि सर्वव्यापी धनञ्जयः क्रमेणाभ्यस्यमानोऽयं प्राणायामा प्रमाणवान् निर्दहत्यखिलं दोषं कर्तु देहं च रक्षति प्राणे तु विजिते सम्यक् तच्चिन्नान्युपलक्ष्येत् विणमूत्रश्लेष्मणां तावद् अल्पभावा प्रजायते बहुभोजनसामर्थ्य चिरादुच्छ्वासनं तथा लघुत्वं शीघ्रगामित्वम् उत्साह स्वरसौष्ठवम् सर्वरोगक्षयश्चैव बलं तेजासुरूपता धृतिर्मेधायुवत्तं च स्थिरता च प्रसन्नता तपांसि पापक्षयता यज्ञदानवृतादयः प्राणायामस्य तस्यैते कलां नारन्ति षोडशीम् इन्द्रियाणि प्रसक्तानि यथा संविषयेष्विह आहत्य यन्निगृह्णाते च प्रत्याहार उच्यते नमः पूर्वाणीन्द्रियाणि स्वर्गं नरकमेव च निग्रहीत निसृष्टानि स्वर्गाय नरकाय च तस्मात् सुखार्थे मतिमान् ज्ञानवैराग्यमास्थितः इन्द्रियास्वान्निगृहासु स्वात्मनात्मानमुद्धरेत् धारणानाम चित्तस्य स्थानबन्धा समासता स्थानं च शिव एकैको नान्यद्दोषत्रयं यतः कालंकं चावधिकृत्य स्थाने वस्थापितं मना न तु पृच्छवते लक्ष्याद्वारणाश्चान्न चान्यथा मनसा प्रथमं स्थैर्यं धारणाता प्रजायते तस्माद्धीरं मनः कुर्याद्धारणाभ्यासयोगतः ध्यैचिन्तायां स्मृतो धातु शिवचिन्तां मुहुर्मुहुः अव्याक्षिप्तेन मनसा ध्यानं नाम तदुच्यते
स्थित चित्तस्य सदृशा प्रत्ययस्य या प्रत्ययांतर निर्मुक्ता प्रवाहो ध्यानमुच्यते सर्वमन्यत् परित्यज्य शिव एव शिवंकरः परो धेयोधि देवेशः समाप्तार्थर्वणे श्रुतिः तथा शिवापराधेया पर्वभूतगतौ शिवौ तौ श्रुतौ स्मृतिशास्त्रेभ्यः सर्वगौ सर्वदोदितौ सर्वज्ञौ सततं धेयौ नानारूपविभेदतः विमुक्ते प्रत्यया पूर्वा प्रत्ययश्चाणिमाधिकम् इत्येतद्विविधं ज्ञेयं ध्यानस्यास्य प्रयोजनम् ध्याता ध्यानं तथा ध्येयं यच्च ध्यानप्रयोजनम् एतच्चतुष्टयं ज्ञात्वा योगं युञ्जीत योगवित् ज्ञानवैराग्यसम्पन्ना श्रद्धधाना क्षमान्विता निर्ममश्च सदोत्साही ध्याति तं पुरुषा स्मृता जपान् शान्ता पुनर्ध्याये ध्यानान् शान्ता पुनर्जपेत् जपध्यानाभियुक्तस्य क्षिप्रं योगा प्रसिद्ध्यति धारणा द्वादशायामा ध्यानं द्वादश धारणं ध्यान द्वादशकं यावत् समाधि रविधीयते समाधिर्नाम योगाङ्गमन्तिमं परिकीर्तितं समाधिना च सर्वत्र प्रज्ञा लोका प्रवर्तते यदर्थमात्मनिर्भासं स्थितिमित्तो दधिवस्थितं स्वरूपशून्यवद्भानं समाधिरभिधीयते ध्येये मना समावेशे पश्येदपि च सुस्थिरं निर्वाणानलवद्योगी समाधिस्था प्रगीयते न शृणोति न चाघ्राति न जल्पति न पश्यति न च स्पर्शं विजानाति न संकल्पयते मनः न वाभिमन्यते किञ्चित् वध्यते न च काष्ठवत् एवं शिवे विलीनात्मा समाधिस्थ इहोच्यते यथा दीपो निवातस्था स्पन्दते न कदाचन तथा समाधिनिष्ठोऽपि तस्मान्न विचलेत् सुधि एवमभ्यसतश्चारं योगिनो योगमुत्तमम् तदन्तराया नश्यन्ति विघ्ना सर्वे शनैः शनैः इति श्रीशिवमहापुराणे सप्तम्यां वायुसंहितायां वायुनैमिषेयर्षिसंवादे उत्तरभागे योगगतिवर्णनं नाम सप्तत्रिंशोऽध्यायः ॐ नमः शिवाय।